संस्कृतसम्भाषणमाध्यमेन जनानां मनस्सु अद्य संस्कृतविषये याः भावनाः सन्ति, संस्कृतं कठिनं, निर्जीवम्, एकवर्गीयम् इत्यादि तासां भावनानां निवारणं कृत्वा संस्कृतं सरलं, सम्भाषणयोग्यं, पुनरुज्जीवनयोग्यं, पुनः व्यवहारभाषा भवितुमर्हति। संस्कृतभाषा सर्वेषां भाषा। संस्कृतभाषा भारतस्य पुनरुत्थानाय विश्वकल्याणाय च अनिवार्या इति भावनिर्माणं तत् कार्यं यथा वृष्ट्याः अनन्तरं भूमिः आर्द्रा भवति, भूमिः आर्द्रा भवति चेदेव कर्षणं कृत्वा तत्र बीजवापं कृत्वा कृषिं कर्तुं शक्यते। तद्वत् वर्षणस्य भूम्याः आर्द्रीकरणस्य कार्यं संस्कृतसम्भाषणशिबिराणां द्वारा भवति। सम्भाषणशिबिराणां माध्यमेन वयं न केवलं संस्कृतभाषायाः शिक्षणं कुर्मः, अपि तु संस्कृतस्य प्रचाराय यानि यानि कार्याणि करणीयानि तेषां सर्वेषां कार्याणां साधनाय यः कार्यकर्तृगणः अपेक्षितः तस्य कार्यकर्तृगणस्य अपि च तस्य अपेक्षितस्य सर्वग्रामव्यापिनः, सर्वस्थानव्यापिनः, सर्ववर्गव्यापिनः संघटनस्य निर्माणम् अपि वयं संस्कृतसम्भाषणमाध्यमेन कुर्मः। संस्कृतसम्भाषणम् इत्येतत् किञ्चन अत्यन्तं लघु सामान्यम् उपकरणम् इति यद्यपि दृश्यते, तथापि तस्य अत्यन्तं महत्त्वमस्ति। मातुः शारदायाः वाग्देवी इति नाम अस्ति। वाग्देव्याः उपासना कथं करणीया? वाग्देव्याः उपासना वचसा करणीया। अतः वयं संस्कृतेन भाषणम् इत्येतत् वाग्देव्याः उपासना इति मन्यामहे। तथा संस्कृतेन सम्भाषणम् इति वाग्देव्याः शारदायाः पूजा। किञ्च अस्माकं यः संस्कृत अभिमानः अस्ति, सः संस्कृत अभिमानः वाचा प्रतिबिम्बितः भवति, अभिव्यक्तः भवति। यदि अन्ये जनाः इतरभाषायां स्वभाषया भाषणं गौरवं मन्यन्ते, वयं संस्कृतेन भाषणं गौरवं मन्यामहे। एवं प्रेम्णा, अभिमानेन, अनुरागेण, स्वाभिमानेन च वयं संस्कृतेन भाषणं कुर्मः, न तु अहङ्कारेण, विनयेन च। संस्कृतभाषा माध्यमेन संस्कृतस्य पाठनमपि इदानीं कथं प्रवर्तते? देशे संस्कृतस्य शिक्षणम् अन्यभाषामाध्यमेन पाठ्यते, संस्कृतस्य पाठनम् अन्यभाषामाध्यमेन भवति। कन्नडं कन्नडमाध्यमेन पाठ्यते, मराठी मराठीमाध्यमेन, हिन्दी हिन्दीमाध्यमेन, इंग्लिश माध्यमेन, फ्रेंच माध्यमेन, स्पैनिश माध्यमेन, डॉइस्ट माध्यमेन पाठ्यते। परन्तु विश्वे संस्कृतभाषा एका एव भाषा, या भाषा अन्यभाषा माध्यमेन पाठ्यते। भारते ब्रिटिशानाम् आगमनात् पूर्वम् अत्र संस्कृतमाध्यमेन पाठनं प्रचलति स्म, न तु अन्यभाषा माध्यमेन। किं प्रमाणम् इति पृच्छति चेत् अद्य विश्वे भारते सर्वत्र विद्यमान 45,00,000 पाण्डुलिपि ग्रन्थान् पश्यतु। कस्मिन्नपि पाण्डुलिपि ग्रन्थे संस्कृतस्य अनुवादः न लभ्यते, संस्कृतस्य संस्कृतव्याख्यानानि लभ्यन्ते। एतदेव प्रमाणम् अन्यभाषा माध्यमेन न पाठ्यते स्म इत्यत्र। परन्तु ब्रिटिशानाम् आगमनानन्तरं संस्कृतस्य अन्यभाषा माध्यमेन पाठनस्य प्रारम्भः जातः। किमर्थं? ब्रिटिशानां संस्कृतशिक्षणस्य उद्देशः आसीत् संस्कृतवाङ्मयस्य अवगमनम् इतर यूरोपीय भाषासु अनुवादः इति। तदर्थं ते तदा इंग्लिश शिक्षणे या पद्धतिरासीत्, व्याकरण अनुवाद पद्धतिः इति, व्याकरणनियमानां पाठनस्य अनुवादस्य च शिक्षणं ते तामेव पद्धतिम् अत्र भारते अपि आनीतवन्तः। परिणामतः गत 200 वर्षेषु संस्कृतस्य अन्यभाषा माध्यमेन पाठनस्य कारणतः अद्य समग्र भारतदेशे ये 5 लाख संस्कृत शिक्षकाः सन्ति, तेषां 5 लाख संस्कृत शिक्षकाणाम् अपि संस्कृतेन अभिव्यक्तेः अभ्यासः नास्ति। यतः ते तदर्थं न पाठिताः, केवलं श्रवणमात्रं भवति, लेखनमपि नास्ति संस्कृते। संस्कृतकक्षासु संस्कृतेन लेखनं न भवति। संस्कृतकक्षासु संस्कृतेन लेखनं कदा भवति? परीक्षा समये। तस्य परिवर्तनं करणीयं। संस्कृत
कस्याश्चिदपि भाषायाः यानि चत्वारि कौशलानि भवन्ति तेषां चतुर्णामपि कौशलानां संस्कृतेन अपि पाठनं भवेत्। एवं संस्कृतशिक्षणे अपि अस्माभिः परिवर्तनम् आनेतव्यम्। संस्कृतस्य संस्कृतमाध्यमेन पाठनं भवेत्, परीक्षासु संस्कृतस्य लेखनं संस्कृतेन भवेत्। एवं प्रकारेण संस्कृतशिक्षणे परिवर्तनं, संस्कृतशास्त्रपरम्परायाः पुनरुज्जीवनं, वेदपरम्परायाः पुनरुज्जीवनं, येषां वेदानां पूर्वं 32,उत्तर-1,000 वेदशाखाः आसन्, अद्य केवलं 13 शाखाः उपलब्धाः सन्ति। केवलं 12 शाखाः उपलब्धाः इति वयं चिन्तयामः स्म, परन्तु 4 वर्षेभ्यः पूर्वं वयं ज्ञातवन्तः राजस्थानस्य बांसवाड़ा इत्यत्र शाङ्खायन शाखा इति शाखा काचित् उपलब्धा अस्ति, जीवन्ती अस्ति। परन्तु विविध राज्यानां स्थितिं पश्यति चेत् कातिचन राज्यानि सन्ति तत्र एकापि वेदशाखा न लभ्यते। हरियाणा प्रान्तं स्वीकरोतु, झारखण्ड प्रान्तं स्वीकरोतु, छत्तीसगढ़ प्रान्तं स्वीकरोतु, पञ्जाब प्रान्तं स्वीकरोतु, एवं प्रान्तानां संख्या सुदीर्घा भवति यत्र एका अपि वेदशाखा न जीवति, एकोऽपि वेदविद्वान् न लभ्यते। शास्त्रपरम्परां स्वीकरोतु, बहूनि शास्त्राणि अद्य नष्टानि, बहूनां शास्त्राणाम् अद्य केवलं पाठ्यक्रमः वर्तते, न गुरवः न शिष्याः। कतिचन राज्यानि स्वीकरोतु, येषु राज्येषु एकमपि शास्त्रं न जीवति। छत्तीसगढ़ स्वीकरोतु, झारखण्ड स्वीकरोतु, हरियाणा स्वीकरोतु, पञ्जाब स्वीकरोतु, कतिचन शास्त्राणि तत्र लुप्तान्येव। वस्तुतः अस्माकं स्वप्नमस्ति प्रतिराज्यं प्रत्येकं वेदशाखा पुनरुज्जीविता भवेत्, प्रतिराज्यं प्रत्येकं शास्त्रं पुनरुज्जीवितं भवेत्, पुनश्च व्युत्पन्नाः शास्त्रज्ञाः प्रति जनपदं लभ्येन। तथा अस्माभिः तादृश दृश्य निर्माणं करणीयम्। अपि च अस्माकं कार्यस्य उद्देशः केवलं संस्कृत संभाषण शिक्षणं न, संस्कृत संभाषण शिक्षणं प्रथम सोपानमात्रं, द्वितीय सोपानं भाषायां प्रभुत्व संपादनं। यथा वयं मातृभाषया अभिव्यक्तिं कुर्मः, धारा प्रवाह रूपेण शुद्धतया, सरलतया, सुन्दरतया, शैल्या वयं मातृभाषया वदामः, तथा एकैकः अपि संस्कृत छात्रः संस्कृतेन अपि तया रीत्या सुन्दरतया, प्रौढतया, सर्वविध रीत्या संस्कृतेन अभिव्यक्तिं कर्तुं शक्नुयात्, संस्कृत वाङ्मये निष्णातः भवेत्। तत् द्वितीय सोपानं। तृतीय सोपानं सः शास्त्रज्ञः भवेत्। चतुर्थ सोपानम् अद्य 4800 ग्रन्थालयेषु संगृहीताः 45 लक्ष ताडग्रन्थाः सन्ति। भारतात् बहिः 5 लक्ष ताडग्रन्थाः सन्ति। केन्द्र सर्वकारस्य सर्वेक्षणानुसारं ग्रामेषु इतोपि 50 लक्ष पाण्डुलिपि ग्रन्थाः सन्ति। आहत्य 1 कोट्यधिक पाण्डुलिपि ग्रन्थाः सन्ति। ताः 1 कोट्यधिक पाण्डुलिपि ग्रन्थाः ते 14 लिपिषु लिखिताः सन्ति। कासुचित् लिपिषु विद्वांसः एव पठितारः एव न सन्ति। उदाहरणार्थं कश्मीरस्य शैवशास्त्रस्य 7.5 लक्ष ताडग्रन्थाः सन्ति शारदालिप्यां लिखिताः। देशे 10 जनाः अपि न सन्ति ये शारदालिपिं पठितुं शक्नुयुः इति। तर्हि तेषां 7.5 लक्ष शैवग्रन्थानां का गतिः? लिपीनां पुनः एतत् करणीयं, पाण्डुलिपि ग्रन्थानां सम्पादनं प्रकाशनं च करणीयं। परन्तु के विद्वांसः कस्यचित् ताडलिपि बन्धस्य उद्घाटनं करोति चेत् सः ग्रन्थराशिः तत्र कस्य शास्त्रस्य इति ज्ञातुमपि जनाः न सन्ति अद्य अवगमन्तारः। तत्र तर्हि परिवर्तनम् अपेक्षितं। संस्कृते नवसाहित्य निर्माणं करणीयं। 5 लक्ष संस्कृत शिक्षकाः अद्य ये देशे सन्ति तेषां प्रशिक्षणं करणीयं। न केवलं संस्कृत भाषया अपि तु संस्कृत माध्यमेन पाठनं कथं करणीयम् इति तस्य प्रशिक्षणं करणीयं। सार्वत्रिक विद्यालयेषु, आधुनिक विद्यालयेषु च संस्कृत शिक्षणस्य व्यवस्था करणीया। अपि च संस्कृतस्य शास्त्राणाम् अपि च विज्ञानस्य च संयोजनं करणीयम्। अद्य संस्कृतज्ञः आधुनिक विज्ञानं न जानाति,
आधुनिक विज्ञानी संस्कृत विषयं न जानाति द्वयोः संगमः भवेत् पाश्चात्य पौर्वात्य विद्ययोः संगमः भवेत् प्राचीन आधुनिक विषययोः संगमः भवेत् तत्र शोधकार्यं भवेत् एवं प्रकारेण अपि च यत् वयं संस्कृतभारत्याः कार्यं किम् इति पृष्टे सति तत्र यत् गीतायां यथा उक्तं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे इति भगवतः कार्यं भगवान् उक्तवान् भगवतः कार्यं त्रीणि कार्याणि शिष्टरक्षणं परित्राणनं विनाशनं संस्थापनम् इति तत्र परित्राणाय साधूनाम् इति उक्तं साधूनां सज्जनानाम् इति सर्वत्र व्याख्यानं भवति परन्तु जनमात्र निर्देशः तत्र न कृतः साधूनाम् इति विशेषणं साधूनां जनानां विचाराणां व्यवस्थानाम् अपि च संस्थानाम् एवमेव दुष्कृतां जनानां विचाराणां संस्थानां व्यवस्थानां धर्मस्य संस्थापनं कुत्र व्यक्तिजीवने धर्मस्य संस्थापनं कुटुम्बजीवने धर्मस्य संस्थापनं समाजजीवने धर्मस्य संस्थापनं शिक्षायां धर्मः वाणिज्ये धर्मः उद्योगे धर्मः प्रशासने धर्मः न्याये धर्मः राष्ट्रजीवनस्य सर्वक्षेत्रेषु धर्मः तस्य धर्मस्य संस्थापनं एवं प्रकारेण अस्माभिः संस्कृत संभाषणतः आरभ्य तावत् पर्यन्तं विश्वकल्याणपर्यन्तम् अस्माकं संस्कृतभारत्याः चिन्तनमस्ति संस्कृत संभाषण माध्यमेन संस्कृत भाषायाः पुनः उज्जीवनं संस्कृत भाषायाः उत्थानेन ज्ञान परंपरायाः भारतीय ज्ञान परंपरायाः उत्थानं भवति पुनरुत्थानं भवति भारतीय ज्ञान परंपरायाः उत्थानेन भारतीय जीवन आदर्शाणां संस्कृत्याः धर्मस्य च उत्थानं भवति तेन भारतस्य कल्याणं भवति भारतस्य उन्नत्या एव पुनः विश्वस्य कल्याणं भवति एवं संस्कृत संभाषणतः विश्व कल्याण पर्यन्तं संस्कृत भारत्याः चिन्तनमस्ति वयं सामान्यतः यदा दूरभाषां स्वीकृत्य वदामः दूरभाषायाम् उन्नीय हरि ओम् इति आरम्भं कुर्मः संभाषणे हरि ओम् तः वेदपर्यन्तम् अस्माकं चिन्तनमस्ति इति वयं कदाचित् वदामः अस्माकं कार्यकर्तारः स्वति नागराजमहोदयः सर्वदा एतं विषयम् अस्मान् बोधयति स्म एवं प्रकारेण संस्कृतभारत्याः कार्यम् एतादृशं विशालं कार्यं तत् कार्यं कर्तुं यत् मूलभूत एकः कार्यक्रमः अस्ति संस्कृत संभाषण शिबिरम् इति अयं कश्चन एकः प्राथमिकः मुख्यभूतः उपक्रमः तस्य संभाषण शिबिरस्य 10 दिनावधिकस्य प्रतिदिनं घण्टाद्वयम् इति 10 दिनावधौ सामान्य लोकस्य सामान्य संस्कृत संभाषण परिचयः भवति येन च तस्मिन् आत्मविश्वास निर्माणं भवति यत् अहमपि संस्कृतेन वक्तुं शक्नुयाम् इति एवं तस्य संभाषण शिबिरस्य सञ्चालनं कथं करणीयम् इत्यस्य प्रशिक्षणम् एतस्मिन् सप्ताहात्मक वर्गे भविष्यति महाछात्रवर्गे एतस्मिन् वर्गे स्वस्य अस्माकमपि सर्वेषां शिक्षार्थिनां संस्कृतभाषायां तत्र प्रौढिमता सरलता सहजता धारा प्रवाहिता कथं स्यात् इति तद्विषयेपि भाषा सौष्ठवस्यापि प्रशिक्षणं भवति अपि च भाषा कथं पाठनीया इत्यस्यापि प्रशिक्षणं भवति संस्कृतभारत्याः विविधकार्याणाम् अपि अस्माकं प्रशिक्षणं भवति अन्ते च अहम् एकमेव अंशं निवेद्य अहं समापयामि तत् किम् इत्युक्ते वयम् अत्र विद्यमानाः ये स्मः संस्कृतछात्राः संस्कृतशिक्षकाः अत्र प्रशिक्षणार्थम् इदानीं कर्णाटकराज्यस्य दक्षिणभागात् 55,100 छात्राः अत्र समागताः सन्ति शिक्षार्थिनः तेषु संस्कृतशास्त्री आचार्य BA MA इत्यादि शिक्षार्थिनः अपि सन्ति तेन सह आधुनिक विषयेषु कुत्र क्वचित् BBM क्वचित् इंजीनियरिंग अथवा एवं आधुनिक विषयेषु अधीयानाः छात्राः परन्तु सायं सप्ताहान्ते संस्कृतं पठित्वा इदानीं भाषाम् अधिगतवन्तः तादृशाः अपि अत्र शिक्षार्थिनः सन्ति अत्र विद्यमानाः वयं न केवलं संस्कृतछात्राः न केवलं संस्कृत अनुरागिणः परन्तु भावी संस्कृत शिक्षकाः शिक्षकः इत्युक्ते भित्तिचतुष्टयस्य मध्ये केवलं पाठयति इति न समाजे तत्र तत्र गत्वा यत् संस्कृतं यावत् संस्कृतं जानाति तावतः यः पाठनं करोति सः संस्कृतशिक्षकः अत्र वयं सर्वे संस्कृतशिक्षकाः संस्कृतकार्यकर्तारश्च
ಸಂಸ್ಕೃತ ಅನುರಾಗಿಣಃ, ಸಂಸ್ಕೃತ ಕಾರ್ಯಕರ್ತಾರಃ, ಕಾರ್ಯವಕ್ತಾನ, ಕಾರ್ಯದ್ರಷ್ಟಾನ, ಕಾರ್ಯಲೇಖಕಃ ನ, ಕಾರ್ಯಪ್ರೇಕ್ಷಕಃ ನ, ಕಾರ್ಯಕರ್ತಾರः। दिनपत्रिकासु दिनपत्रिका भवति, साप्ताहिकपत्रिका भवति, पाक्षिकपत्रिका भवति, मासिकपत्रिका भवति, त्रैमासिकी, षाण्मासिकी एवं भिन्नभिन्नप्रकाराः भवन्ति। वयं कार्यकर्तारः किं पाक्षिककार्यकर्तारः, साप्ताहिककार्यकर्तारः, मासिककार्यकर्तारः, त्रैमासिककार्यकर्तारः नैव, दैनिककार्यकर्तारः। प्रतिदिनं प्रतिक्षणं वयं कार्यकर्तारः। वयं यत्र गच्छामः तत्र संस्कृतं नयामः अस्माभिः सह। यत्र गच्छामः ये लभ्यन्ते तान् वयं संस्कृतं पाठयामः। एकवाक्यं पाठयामः, त्रीणि वाक्यानि पाठयामः, यावत् जानीमः तावत् पाठयामः। संस्कृतपाठनमेव अस्माकं जीवनं। यतः अद्य भारतस्य 125 कोटि जनानां द्विधा विभागः, संस्कृतज्ञविभागः, संस्कृत अनभिज्ञविभागः इति द्विधा विभागं कुर्मः। ये संस्कृतं न जानन्ति ते सर्वेपि संस्कृतं पाठनीयाः। अर्थात् भारतस्य 125 कोटि जनानां संस्कृत शिक्षणं करणीयम् अस्माभिः। पुनरपि एकः कालः आनेतव्यः यस्मिन् काले भारतस्य 100 कोटि जनाः संस्कृतेन वदेयुः। पुनरपि एकः कालः अस्माभिः आनेतव्यः यत्र एतादृश क्रीडाङ्गणेषु क्रीडन्तः बालाः अपि संस्कृतेन वदेयुः। पुनरपि एकः कालः अस्माभिः आनेतव्यः यत्र गृहेषु प्रेङ्का गीतानि संस्कृतेन गीयेरन्। पुनरपि एकः कालः अस्माभिः आनेतव्यः यत्र मार्गेषु गच्छन्तः जनाः संस्कृतेन आलपन्तः गच्छेयुः। पुनरपि एकः कालः अस्माभिः आनेतव्यः यत्र चलच्चित्रमन्दिरेषु चलच्चित्राणि अपि संस्कृतेन दर्शयेयुः। पुनरपि एकः कालः अस्माभिः आनेतव्यः यदा प्रयोगालये, कार्यालये, यन्त्रागारे, गृहे, विपण्याम्, आपणे, लोकयाने, रेलयाने, विमानयाने, भारते, भारतात्मक अन्यदेशेषु सर्वत्र जनाः संस्कृतेन व्यवहारं कुर्युः। तादृशकालः अस्माभिः आनेतव्यः। केन प्रकारेण वयम् आनयामः? केन्द्रसर्वकारस्य कृपया न, राज्यसर्वकारस्य कृपया न। वयं संस्कृतकार्यं सर्वकाराधीनं न चिन्तयामः। वयं जनबलेन एतत् कार्यं साधयामः। वयं सर्वकारसमीपं न गच्छामः, परन्तु जनसमीपं गच्छामः। प्रजातन्त्रं, प्रजानां जागरणं कुर्मः, जनहृदयेषु स्वाभिमाननिर्माणं कुर्मः, जनहृदयेषु पुनः प्राचीन भारतीय परम्परा विषये अभिमाननिर्माणं कुर्मः, जनानां जीवने पुनः प्राचीन भारतीय जीवन आदर्शानां निर्माणं कुर्मः, संस्कृतभाषामाध्यमेन जनसंस्कारं कुर्मः, जनशिक्षणं, जनसङ्ग्रहः, जनसंस्कारः एतदस्माकं कार्यमस्ति। एतत् कार्यं वयम् इतरेषां कृपया न, परन्तु संस्कृतकार्यकर्तारः वयम् अस्माकं परिश्रमेण एतत् कार्यं साधयामः, त्यागेन एतत् कार्यं साधयामः, रक्तं स्वेदं कृत्वा कार्यं कृत्वा एतत् कार्यं साधयामः। एवं प्रकारेण वयं सर्वे अपि स्वजीवनदानेन, समयदानेन, धनदानेन, बुद्धिशक्तिदानेन, अपि च स्वजीवनदानेन अन्य आकाङ्क्षाः विना एतत् कार्यं कुर्मः। प्रशंसायाः आकाङ्क्षा न, पुष्पहारस्य आकाङ्क्षा न, अध्यक्षस्थानस्य आकाङ्क्षा न, पदस्य आकाङ्क्षा न, अन्य कापि आकाङ्क्षा नास्ति। एका एव आकाङ्क्षा, संस्कृतभाषा पुनः जनभाषा भवेत्। एका एव आकाङ्क्षा, शास्त्रपरम्परा पुनरुज्जीविता भवेत्। एका एव आकाङ्क्षा, वेदपरम्परा पुनः उज्जीविता भवेत्। एका एव आकाङ्क्षा, भारतमाता पुनः जगज्जननी भवेत्। एका एव आकाङ्क्षा, पुनः धर्मस्य पुनः संस्थापनं भवेत्। एतस्मिन् कर्मणि अस्मभ्यं जगद्गुरवः आशीर्वादं कुर्वन्तु इति प्रार्थये। अधुना ध्येयमन्त्रं पठामः। पाठयति